त्वत्तीरे मणिकर्णिके हरिहरौ सायुज्यमुक्तिप्रदौ वादन्तौ कुरुतः परस्परमुभौ जन्तौ प्रयाणोत्सवे मद्रूपो मनुजोऽयमस्तु हरिणा प्रोक्तः शिवस्तक्षणात् तन्मध्याद् भृगुलाञ्छनो गरुडगः पीताम्बरो निर्गतः। इन्द्राज्यास्त्रिदशा पतन्ति नियतं भोगक्षये ये पुनर्जायन्ते मनुजास्ततोऽपि पशवः कीटापतङ्गादयः ये मातर्मणिकर्णिके तव जले मज्जन्ति निष्कल्मषाः सायुज्येऽपि किरीटकौस्तुभधरा नारायणास्युन्नराः। काशीधन्यतमा विमुक्तनगरी सालङ्कृता गङ्गया तत्रेयं मणिकर्णिका सुखकरी मुक्तिर्हि तत्किङ्करी स्वर्लोकस्तुलितः सहैव विबुधैः कास्या समं ब्रह्मणा काशीक्षोणितले स्थिता गुरुतरा स्वर्गो लघुत्वं गतः। गङ्गातीरमनुत्तमं हि सकलं तत्रापि कास्युत्तमा तस्यां सा मणिकर्णिकोत्तमतमा यत्रेश्वरो मुक्तिदः देवानामपि दुर्लभं स्थलमिदं पापौघनाशक्षमं पूर्वोपार्जितपुण्यपुञ्जगमकं पुण्यैर्जनैः प्राप्यते। दुःखाम्भोधिगतो हि जन्तुनिवहस्तेषां कथं निष्कृतिः ज्ञात्वा तद्धि विरिञ्चिना विरचिता वाराणसी सर्मदा लोकाः स्वर्गसुखास्ततोऽपि लघवो भोगान्तपातप्रदाः काशी मुक्तिपुरी सदाशिवकरी धर्मार्थमोक्षप्रदा। एको वेणुधरो धराधरधरः श्रीवत्सभूषाधरः योऽपि एकः किल शङ्करो विषधरो गङ्गाधरो माधवः ये मातर्मणिकर्णिके तव जले मज्जन्ति ते मानवाः रुद्रा वा हरयो भवन्ति बहवस्तेषां बहुत्वं कथम् त्वत्तीरे मरणं तु मङ्गलकरं देवैरपि श्लाघ्यते शक्रस्तं मनुजं सहस्रनयनै द्रष्टुं सदा तत्परः आयान्तं सविता सहस्रकिरणैः प्रत्युद्गतो भूत् सदा पुण्योऽसौ वृषगोऽथवा गरुडगः किं मन्दिरं यास्यति। मध्याह्ने मणिकर्णिका स्नपनजं पुण्यं न वक्तुं क्षमः स्वीयैरब्धशतैश्चतुर्मुखधरो वेदार्थदीक्षा गुरुः योगाभ्यासबलेन चन्द्रशिखरस्तत्पुण्यपारङ्गतः त्वत्तीरे प्रकरोति सुप्तपुरुषं नारायणं वा शिवम् कृच्छैकोटिशतैः स्वपापनिधनं यच्छाश्वमेधैः फलं तत्सर्वे मणिकर्णिका स्नपनजे पुण्ये प्रविष्टं भवेत् स्नात्वा स्तोत्रमिदं नरः पठति चेत् संसारपाधोनिधिं तीर्ध्वा पल्वलवत् प्रयाति सदनं तेजोमयं ब्रह्मणः तेजोमयं ब्रह्मणः तेजोमयं ब्रह्मणः।